सिद्धेश्वर महादेवाय च पार्वती च वाहन सहिताय च आयुध सहिताय गणेश कार्तिकादि सपरिवार सहितांग पांग सपरिवार सहिताय अत्र आगच्छ, मम पूजा गृहणां कुरु। ॐ। ॐ श्री शत्रुघ्नाय नमः। शत्रुघ्नं नमस्तुभ्यं आगच्छ सह प्रियं। श्रीपीठस्य पश्चिमभागे पूजनं स्वीकुरु मे। ॐ श्री शत्रुघ्नाय नमः। ॐ श्री सपत्नीका ॐ श्री भरताय नमस्तुभ्यं आगच्छ सह प्रियं। पीठकस्य शत्रुघ्नाय नमः। सपत्नीकाय शत्रुघ्नाय आगच्छ यतिशम्। ତାଙ୍କେ ଆସିବେ, ତାଙ୍କେ ଷ୍ଟାର୍ଟ କରିବେ ଆଉ। ॐ श्री हनुमतं नमस्तुभ्यं आगच्छ कृपानिधे। पूर्वभागे समाधिष्ठं पूजनं स्वीकुरु प्रभो। मम पूजाग्रहणं कुरु। ॐ अथ पद प्रधानपूजा च करोत्या विधिपूर्वकं पुष्पाञ्जलि गृहीत्वा तु ध्यानं कुर्यात् परम्। ॐ रक्ताम्भोजलावधि ॐ रक्ताम्भो जलजद्दलाभिरामं नयनं पीताम्बराळकृतं श्यामालं द्विभुजं प्रसन्नवदनं सीतया शोभितं कारुण्यामृतसागरं प्रियगणैः धाता विभादितं वन्दे विष्णु सदा सेवी वन्दे विष्णु शिवादिसेव्यमनिशं भक्तेश सिद्धिप्रदम्। आगच्छ जानकीनाथं जानक्या सह राघवं गृहणा मम पूजां च वायुपुतविधियुतं सुवर्णरचितं रामं दिव्याकरणशोभितम् आसनहि मया दत्तं गृहणं मणिस्थितिदम्। ॐ श्री रघुनाथ देव सहिताय श्री सपरिवार बान्धव सहिताय अत्र आगच्छ आसनं नमः। ॐ गणपते नमः। ॐ भूमाय नमः। ॐ बुधाय नमः। ॐ बृहस्पते नमः। ॐ श्री ସେ ସମୁଦ୍ରକୁ ଡେଇଁ ପଡ଼ିବ। ॐ।